श्रीपुष्पदन्त उवाच महीं न पारं ते परमविदुषो यद्दशदृशि स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरा अथा वाच्यः सर्वः समतिपरिणामावधिगृह्णान् ममापेशस्तोत्रे हरनिरपवादपरिकर अतीतः पन्थानं तव च महिमा वाङ्मनसयो रताद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषया पदेतर्वार्चिने पतति न मनः कस्य न वच मधुस्फीता वाचः परममृतं निर्मितवता स्तव ब्रह्मन् किं वा गपि सुरगुरुर्विस्मयपदं ममातेतां वाणीं गुणकथनपुण्येन भवता पुनामीत्यार्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत्तज्जगदुदय रक्षा प्रलयकृत् त्रयी वस्तु व्यस्तं त्रिषु गुणभिन्नासु तनुषु अभाव्यानामस्मिन् वरदरमणीयामरमणिं विहन्तुं व्याक्रोशिं विदधत यैके जडधिया किमिहा किं काय सकलु किमुपायस्त्रिभुवनं किमाधारो दाता सृजति किमुपादान इति च अतर्कैशोरैत्वयि अनवसरदुस्थो हतधिया कुतर्कोऽयं कांश्चिन्मुखरयति मोहाय जगता अजन्मानो लोका किमवयववन्तोऽपि जगता अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवनजनने का परिकरो यतो मन्दास्त्वां प्रत्यमरवरशंसेरत इमे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदपत्यमिति च रुचीनां वैचित्र्यादृजकुटिलनानापथजसां नृणामेको गम्यास्त्वमसि पयसामर्णव इव महोक्षखट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीय तव वरदतन्त्रोपकरणं सुरास्तां तां रेधिं ददचि तव वद्भ्रूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्तध्रुवमिदं परो ध्रुव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जीरेमि त्वां न खलु ननु दृष्टा मुखरता तवैश्वर्यं यत्नाद्यदुपरि विरञ्चेर्हरिरध परिच्छेत्तुं याता वनलमनलस्कं नवपुषा
ततो भक्ति श्रद्धा वरगुरुगृणाभ्यां गिरिशयात् स्वयं तस्थेताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैराव्यतिकरम् दशास्यो यद्बाहु नवृतरणकण्डो परवसान् शिरापाद्माश्रेणीरचितचरणाम्भोरुहवले स्थिरायास्त्वाद्भक्ते स्त्रिपुरहरविस्फूर्जितमिदम् अमोस्य त्वसेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयत अलाभ्यापातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठातय्यासि ध्रुवमुपचितोर्मयेऽति कला यद्रेदिं श्रोत्राम्नो वरद परमोच्चैरपि सति मधश्चक्रे बाण परिजनविधेया त्रिभुवना न तच्चित्रं तस्मिन् वरिवसितरित्वा चरणयोर् न कास्याप्युन्नतै भवति शिरसस्त्वय्यवनति अकाण्ड ब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविशंसंहृतवत सकल्मासकण्ठे तव न कुरुते नाश्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनाम् असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तं ते नित्यं जगति जयिनो यस्य विशिखा सपास्यान्निशत्वामितरसुरसाधारणमभूत् स्मरा स्मर्तव्यात्मा न हि वशिषुपथ्य परिभव महीपादाघाताद् व्रजति सहसा संशयपदम् पदं विष्णुर्भ्राम्याद् भुजपरिघरोग्नाग्रहगणम् मूर्धौर्धौस्त्यं यात्यनिवृतजटाताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभूता वियद्व्यापीतारा गणगुणितफेनोद्गमरुचि प्रवाहो वाराम्य पृषतलघुदृष्टा शिरसि ते जगद्दीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिमदिव्यं तव वपु रथक्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणे सरयिति दिदाक्षोस्ते कोऽयं त्रिपुरतृणमाण्डम्बरविधिर् विधेयै क्रीडयन्तो न खलु परतन्त्रा प्रभुधिया हरिस्ते सहस्रं कमलबलिमाधाय पदयोर्यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्योद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां
क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदाना प्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरकर्मसु जन क्रियादक्षो दक्ष क्रतुपतिरधीशस्तनुवृताम् ऋषीणामातिर्जं शरणदसदस्या सुरगणा क्रतुभ्रेशस्त्वतः क्रतुफलविधाना व्यसनिनो ध्रुवं कर्तु श्रद्धा विधुरमभिचारायैमका प्रजानाथं नाथ प्रसवमविकं स्वां दुहितरं गतं रोहिद्भूताम्रिरमयिषु मृष्यस्य वपुषा धनुष्पाणिर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरवस श्वलाभर्णाशंसाधृतधनुषुमन्नाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि श्रयणं देवी यमनिरतदेहार्धर्घटना दवैति त्वामद्वा बत वरदमुग्धा युवतय शंशाने श्वाक्रीडा स्मरहर पिशाचा सहचरा श्चिताभस्मालेपः स्रगपि नृकरोटी परिकर अमाङ्गल्यं शीलं तव भवतु न मयिबमखिलं तथापि स्मरितॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्षिते सविधमवधायात्तमरुता प्रहर्ष्य द्रोमाणः प्रमदसलिलोत्सङ्गितदृशा यदालोक्यालादं हृदयैव निमज्यामृतमये ददात्यन्तस्तत्त्वं किमपि यमिनस्तात् किल भवान् त्वमार्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नमेवं त्वयि परिणता विव्रतु गिरं न विद्मस्तात्तात्त्वं वयमिह तु यात्वं न भवसि त्रयीं तिस्रो वृत्तिस्त्रिभुवनमतौ त्रीनपि सुरा नकाराधैर्वर्णैस्त्रिभिरविदधतीर्णविकृति तुरीयं ते धाम ध्वनिभिरवरुन्दानमणुभिः समस्तं व्यस्तं त्वां शरणदगृह्णात्योमिति पदं भवः सर्वो रुद्रः पशुपतिरथोग्रसः महां तथा भीमेशान विधियदविधानाष्टकमिदम् अमोऽस्मिन् प्रत्येकं प्रविचरति देवाश्रुतिरपि प्रियायास्मै धाम्ने प्रविहितनमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः
नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्तोद्रिक्तौ मृडाय नमो नमः प्रमासिपदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणतिचेता क्लेशवश्यं क्वचेदं क्व च तव गुणसीमोल्लङ्घिनी शाश्वतधृद्धि इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात्यग्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पात्रमुर्वी लिखति अधिगृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं न याति असुरसुरमुनीन्द्रैरचितस्तेन्दुर्मूलैर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठा पुष्पदन्ताभिधानो रुचिरमलघुवृत्तैस्तोत्रमेतच्चकार अहररनवद्यं दुर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्ता पुमान्य सा भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायो पुत्रवान् कीर्तिमाश्च महेशान्नापरो देवो महिम्नो नापरास्तुते अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरो परं दीक्षादानं तपस्तीर्थं ज्ञानं यागादिका क्रियाः महिम्नास्तव पाठस्य कलां नार्हन्ति षोडशीं कुसुमदशननामा सर्वगन्धर्वराज शिशुशशिधरमौलेर्देवदेवस्य दास स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षे दिव्यदिव्यं महिम्ना सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेता व्रजति शिवसमीपं किन्नरैस्तूयमाना स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्ववासितम् अनुपम्यं मनोहारी शिवमेश्वरवर्णनम् एतेषा वाङ्मयी पूजा श्रीमच्छङ्करपादयो अर्पिता तेन देवेश प्रीयतां मे सदा शिव तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नर सर्वपापविनिर्मुक्ता शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेश
यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर प्रसीद शिवशङ्कर।